इदानीं मीटिंग लॉक कुर्वन् अस्मि अहं। भानुमती भगिनी चायं पिबति वा दुग्धं पिबति वा जलं पिबति किं पिबति? जी जलं पिबामि। एकाकिनी पिबति भवती? अन्येभ्यः पृच्छतु जलम् आवश्यकं वा इति। महोदय नमः शिवाय। मह्यम् एकः सन्देहः अस्ति। जातः कुत्र उपयोगं करोति? पुल्लिंगे जातः स्त्रीलिंगे जाता। निद्रा उत्तमा जाता वा इति शक्यते। सरल जाता इति जननं खलु? जाता जननं न न न न तत् भिन्नतया कुत्रचित् तादृशा प्रयोगाः भवन्ति। अग्रे पठामः। कृते रामः अस्ति। रामः अंगुलीयकं ददाति। रामः आंजनेयस्य कृते अंगुलीयकं ददाति। कस्य कृते अंगुलीयकं ददाति? रामः आंजनेयस्य कृते अंगुलीयकं ददाति। कर्णः कवचं ददाति। कर्णः कस्य कृते कवचं ददाति? कर्णः ब्राह्मणस्य कृते कवचं ददाति। ब्राह्मणस्य कृते कवचं ददाति। रमेशः गोपालस्य कृते मधुरं ददाति। रमेशः शिक्षकस्य कृते सुधाखण्डं ददाति। रमेशः वैद्यस्य कृते धनं ददाति। कस्य कृते धनं ददाति? वैद्यस्य कृते धनं ददाति। इदानीम् अहं सुरेशस्य कृते आभरणं ददामि। कस्य कृते आभरणं ददामि? सुरेशस्य कृते। अहं सुनीलस्य कृते कन्दुकं ददामि। अहं प्रशान्तस्य कृते उपनेत्रं ददामि। आं महोदय। रमेशः अस्ति, गोपालः अस्ति, मधुरम् अस्ति। रमेशः गोपालस्य कृते मधुरं ददाति। स्लाइड कृपया बैकुरु। इदानीं चिन्तयतु, सुजाता भगिनी अस्ति, मधु भगिनी अस्ति। सुजाता भगिनी एका लेखनी अस्ति भवत्याः हस्ते। लेखनी अस्ति भवत्याः हस्ते। लेखनी अस्ति। किमस्ति? धनमस्ति। समीपे किमस्ति? पुस्तकमस्ति। धनमपि स्थापयतु। समीपे धनं स्थापयतु। पुस्तकमस्ति। कुत्र अस्ति? दर्शयतु। पुस्तकं दर्शयतु। तदपि नास्ति, दूरे एव स्थापयति भवती। एकं पुस्तकमस्ति भगिन्याः समीपे। एकं पुस्तकमस्ति। सुजाता भगिनी मधु भगिनी अस्ति खलु? मधु भगिनी भवती पुस्तकं मह्यं पुस्तकम् अपेक्षितम् इति वदतु। ददातु इति पुस्तकं। न सुजाता भगिनी अस्ति खलु? तां वदतु पुस्तकं ददातु इति। न वदतु। अहं पुस्तकं ददामि। मधु भगिनी कस्य कृते पुस्तकं ददाति भवती?
लिखनार्थक पुस्तकं ददाति सुजाता भगिनी कस्याः कृते पुस्तकं ददाति पठनार्थं म्यूट भवन्तु कृपया म्यूट भवन्तु सर्वे म्यूट भवन्तु मधु भगिनी कृष्ण पंजाब महोदय म्यूट भवन्तु ददामि। कृपया सर्वे म्यूट भवन्तु तदा एव सर्वं शक्यते खलु सुजाता भगिनी चारुशिला भगिनी एकाकिनी खादति अन्येभ्यः न ददति भवति तिष्ठतु तिष्ठतु सुजाता भगिनी भवत्याः समीपे पुस्तकमस्ति अस्ति खलु पुस्तकं कस्यै ददाति भवती मधु भगिनी वदति पुस्तकं ददातु भवती कस्याः कृते पुस्तकं ददाति मधु भगिन्याः कृते पुस्तकं ददाति सुजाता भगिनी मधु भगिन्याः कृते पुस्तकं ददाति ज्ञातति स्पष्टं जातम् इदानीं चारुशिला भगिनी एकाकिनी खादन्ती अस्ति किं खादति वदतु वदतु किं खादति न न न न न असत्यं मा वदतु चिन्तयतु चायं पिबतु चायं चायेन सह सुपिष्टिकमपि खादितवती सा एकं सुपिष्टिकं चिन्तयतु बिस्किट् चिन्तयतु चिन्तयतु मधु भगिन्याः कृते चारुशिला भगिनी मधु भगिन्याः कृते सुपिष्टकं ददाति चायं ददाति चायं ददाति कस्याः कृते चायं ददाति मधु भगिन्याः कृते चायं ददाति इदानीं सचिन महोदय अस्ति अनिमेष महोदय अस्ति अनिमेष महोदयस्य समीपे एकं यन्त्रम् अस्ति श्रवणयन्त्रम् अनिमेष महोदयस्य समीपे एकं श्रवणयन्त्रम् अस्ति खलु अनिमेष महोदय सचिन महोदयस्य कृते श्रवणयन्त्रं ददाति शिवशंकर महोदय अस्ति यस कृष्णन महोदय अस्ति शिवशंकर महोदयस्य समीपे धनम् अधिकम् अस्ति यस कृष्णन महोदयं स उक्तवान् मम धनं भवता समीपे स्थापयतु तदा शिवशंकर महोदयः यस कृष्णन महोदयस्य कृते धनं ददाति कृते रोहन महोदयः प्रमोदस्य कृते धनं ददाति प्रमोदस्य कृते वस्त्रं ददाति प्रमोदस्य कृते यन्त्रं ददाति प्रमोदस्य कृते कार्यानं ददाति रोहन महोदय अनिमेषस्य कृते चीटिकां ददाति एकमेकं वाक्यं वक्तव्यम् आदौ इदानीं सुनील कुमार महोदय मूर्ति महोदयस्य निमित्तं भवान् किमपि ददातु वदतु एकं वाक्यम् अहं मूर्ति महोदयस्य कृते पुस्तकं ददामि स्वीकरोमि एक्सीलेंट उत्तमम् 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 एकनिमिषं तिष्ठतु बहवः महापुरुषाः अस्माकं मध्ये सन्ति चैतन्य महोदय वदतु भवान् सुब्रमणि महोदयस्य कृते किमपि ददातु भवान् अहं सुब्रमणि महोदयस्य कृते दूरभाषण यन्त्रं ददामि सुब्रमणि महोदय शंकर महोदयस्य कृते किमपि ददातु अच्छा दूरवाणी प्राप्तवान् एतावत् शीघ्रं वाह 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 एक्सीलेंट सुब्रमणि महोदय शंकर महोदयस्य कृते किमपि अहं शंकर महोदयस्य कृते पुस्तकं ददामि पुस्तकमेव ददाति धनं ददातु किञ्चित् आकाश महोदय हरिशंकर महोदयस्य कृते किमपि ददातु सः ज्येष्ठ अस्ति अहं रोहनस्य महोदयस्य कृते न केवल आकाश न कस्य क्रमाङ्कः आसीत् आकाश महोदयस्य आसीत् खलु वदतु आकाश महोदय अहं संजीवनी न अनन्तरं संजीवनी भगिनी तिष्ठतु भगिनी संजीवनी भगिनी तिष्ठतु भवत्याः ध्वनिः उत्तमः अस्ति तपन महोदय नवीनस्य कृते वदतु किमपि ददातु तस्मै अहं नवीनस्य कृते लेखनीं ददामि एक्सीलेंट अत्युत्तमं भिडे महोदय भवान् मम कृते किमपि ददातु
प्रमोद महोदय अहं प्रमोदस्य कृते महोदय त्यजतु इदानीं भवतः कृते महोदय नास्मि पुत्रैव अस्ति वदतु अहं प्रमोदस्य कृते फलं ददामि ओह ददातु शीघ्रं ददातु बुभुक्षा अपि अस्ति अस्तु माता पुत्रस्य कृते चाकलेहं ददाति शान्तिभाई महोदय भवान् रङ्गराजन् महोदयस्य कृते किमपि ददातु रङ्गराजन् महोदयस्य कृते शङ्कर भाई ददातु रङ्गराजन् अहं राजेन्द्रन् महोदय अस्य धनं ददातु ददामि ददामि पुत्रः अस्ति पुत्रस्य कृते पुत्रस्य व्हाट इज द मीनिंग ऑफ पुत्रस्य कृते पुत्रस्य कृते गणेशः गणेशस्य कृते नवीनः नवीनस्य कृते व्हाट इज द मीनिंग ऑफ कृते गुणशेखरस्य कृते अन्यमिड भवतु कृपया अन्यमिड भवतु इदानीं एका सुनीता भगिनी अस्ति सुनीता भगिनी भवती प्रतीक्षा भगिन्याः कृते किमपि ददातु सा इच्छति अहं प्रतीक्षा भगिन्या कृते पुस्तकं ददामि उत्तमं पवित्रा भगिनी भारती भगिन्याः कृते किमपि ददातु भवती भारती भगिन्याः कृते कृते धनं ददामि धनं ददाति भारती भगिनी धन्यवादः सम्यक् धनम् आगच्छति भवतः समीपे चिन्ता एव न करोतु इदानीं अयोध्यामध्ये बहु धनम् आगच्छन् अस्ति सर्वे धनं ददति इदानीम् अयोध्यानिमित्तं एस् मुरली महोदय चिल्का भगिनी अस्ति भगिन्याः कृते किमपि ददातु अहं सुनीता चिल्का भगिनी भवती तिष्ठतु एस् मुरलीकृष्ण महोदय क्षम्यतां सी मुरलीकृष्ण महोदय चिल्का भगिन्या कृते किमपि ददातु मुरली अहं चिलका भगिन्याः कृते पुस्तकं ददामि पुस्तकं ददामि इदानीम् अनिता भगिनी सुशीलेन्द्र महोदयस्य कृते किमपि ददातु सुशीलेन्द्र महोदयस्य कृते लेखनीं ददामि सम्यगेव श्रीधर भट्ट महोदय धन्यवादः महोदयः श्रीधर भट्ट महोदय मंजुनाथ महोदयस्य कृते किमपि ददातु अहं तस्य कृते किं ददामि वक्तुं न शक्नोमि ओहो एक्सीलेंट पश्यतु उभयं प्रयोगः जातः तस्य कृते तस्याः कृते ज्ञातवन्तः खलु इदानीं श्यामनाथ षष्ठी विभक्ति तिष्ठतु इदानीं मिट् बन्धु श्यामना पवारजी ऑन करोतु श्रीरूपा सेनगुप्ता भगिनी ऑन करोतु अस्मिन् लोके सन्ति खलु आम् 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 तर्हि आम् न खादतु इदानीं वृष्टिकालः अस्ति रुग्णः भविष्यति वदतु भवान् विवेक कुडे महोदयस्य कृते किमपि ददातु सः तु शयनं कुर्वन् स्यात् इदानीं पश्यतु झूलामध्ये झूलता एव करोति सः पश्यतु सः झूलामध्ये झूलनं करोति वदतु एकं वाक्यं वदतु तस्य निमित्तम् अहं प्रमोद पंडित महोदय कृते नमस्कारं ददामि माता पुत्रस्य कृते चपेटिकां ददाति पिता पुत्रस्य कृते चपेटिकां ददाति माता पुत्र्याः कृते चपेटिकां ददाति शिक्षकः छात्रस्य कृते चपेटिकां ददाति गुरुः शिष्यस्य कृते आशीर्वादं ददाति अवगतं खलु स्पष्टम् इदानीं पश्यतु तिष्ठतु इदानीं प्रतीक्षा भगिनी भवत्या वक्तव्यमस्ति श्रीरूपा भगिनी अस्ति
आं महोदय। अस्ति अस्ति अस्ति। श्रीरूपा भगिनी भवती मनीषा भगिन्याः कृते लेखनीं ददाति इति चिन्तयतु। लेखनीं ददाति। परन्तु परन्तु एतत् वाक्यं प्रतीक्षा भगिनी वदिष्यति। प्रतीक्षा भगिनी चिन्तयतु, श्रीरूपा भगिनी मनीषा भगिन्याः कृते लेखनीं ददाति। वाक्यं वदतु। श्रीरूपा भगिनी मनीषा भगिन्याः कृते पुस्तकं ददाति। ददाति। एक्सीलेंट। ददाति। इदानीं श्रीरूपा भगिनी भवती वदतु, सुशीलेन्द्र महोदय रोहन महोदयस्य कृते फलं ददाति। सुशीलेन्द्र महोदय रोहन महोदयाः कृते दयस्य कृते क्षमतां दयस्य कृते फलं ददाति। तदर्थं वीडियो ऑन कृत्वा सर्वाणि वाक्यानि श्रोतव्यानि भगिनी। इदानीं मनीषा भगिनी भवती वदतु, एषा नवीन महोदय अस्ति, गायत्री भगिन्याः कृते एकं चायं ददाति इति चिन्तयतु। मनीषा भगिनी वदतु, नवीन महोदय गायत्री भगिन्याः कृते चायं ददाति। वदतु। नवीन महोदय गायत्री भगिन्याः कृते चायं ददाति। नवीन महोदयः। वाक्यं स्पष्टं वक्तव्यम्। अकारान्त पुल्लिंग शब्दः। नवीन महोदयः गायत्री भगिन्याः कृते चायं ददाति। मधु भगिनी चिन्तयतु, दीक्षा भगिनी अक्षदा भगिन्याः कृते रसगोलकं ददाति इति चिन्तयतु। पश्यतु, दीक्षा भगिन्याः मुखं दृष्ट्वा सा रसगोलकं ददाति इति न दृश्यते। परन्तु भवती चिन्तयतु, दीक्षा भगिनी तस्याः कृते अक्षता भगिन्याः कृते रसगोलकं ददाति। वाक्यं वदतु मधु भगिनी। दीक्षा भगिनी अक्षता भगिन्याः कृते चायं ददाति अथवा रसगोलकं ददाति। यत्किमपि वदतु, वाक्यं सिद्धं करोतु। दीक्षा भगिनी सेकेंड नेम सॉरी आई एम सॉरी अक्षमा। किम् अहं किं तस्याः नाम अक्षता अस्ति, द्वितीया भगिन्याः नाम। मैं दूसरा नाम लेती हूँ गुरुजी, मैं भूल गई। प्रतीक्षा भगिनी प्रतीक्षा भगिनी चारुशीला भगिन्याः कृते रसगोलकं ददाति। सम्यक्, अत्युत्तमम्। सन्न्यस्वरा राव महोदय इदानीं चिन्तयतु। नमस्ते नमस्ते नमस्ते। सुजाता भगिनी प्रतीक्षा भगिन्याः कृते भोजनं ददाति। वाक्यं करोतु, शुद्धं वदतु। भोजनस्य नाम श्रुत्वा प्रसन्ना जाता प्रतीक्षा। पश्यतु, वदतु, वाक्यं वदतु। सुजाता भगिनी कृते न सुजाता भगिनी प्रतीक्षा भगिन्याः कृते ददाति। सुजाता भगिनी प्रतीक्षा भगिनी कृते भोजनं ददाति। भगिन्याः कृते भोजनं ददाति। वनिता मलिगर देवी ए भगिनी। महोदय। गौरव महोदय आं महोदय। इदानीं चिन्तयतु, गौरव महोदय श्रीधर भट्ट महोदयस्य कृते किमपि ददाति। वनिता भगिनी वदतु, वाक्यं शुद्धं। गौरव महोदयः श्रीधर महोदयस्य कृते धनं ददाति। सम्यक्, अधिकं धनम् अस्ति तस्य समीपे। अभिषेकानंद महोदय। सौरभः। आनंद महोदय ऑन करोतु कृपया। भवान् वेङ्कटवर्गनी महोदयस्य कृते किमपि ददातु। वाक्यं वदतु। वेङ्कट महोदयस्य कृते वेङ्कट महोदयस्य कृते धनं ददामि। सम्यक्, उत्तरं ज्ञातं न खलु?
अन्य ददाति अहम ददामि कृते कृते अस्तु अग्रे अग्रे स्लाइड पश्यामः महोदय महोदय रोहन जी अहम प्रमोद महोदयस्य एक रसगोलं ददामि गतम मधुरम भवान् सम्यक् सर्व आनन्दं स्वीकुर्वन्ति सम्यक् एव उत्तमम् उत्तमं महोदय एकं संशयम् अस्ति पुल्लिङ्गशब्दे तस्यः तस्य अस्ति स्त्री तस्य तस्य कस्य एकवारं सर्वे वदन्तु तस्य कस्य एतस्य वदन्तु तस्य कस्य एकस्य तस्य कस्य एतस्य पुल्लिङ्गम् अभवत् पुल्लिङ्गे नपुंसकलिङ्गे चलति तस्य कस्य एतस्य स्त्रीलिङ्गे तस्याः कस्याः एतस्याः कस्याः एतस्याः तस्याः महोदय मम संशयम् इति अस्ति कि भगिनी अस्ति भगिन्याः किं अभवत् भगिन्यस्याः किं न षष्ठी विभक्ति प्रयोग षष्ठी विभक्ति वयं प्रथमदिनेव नदी नद्याः सरस्वती सरस्वत्याः इति पठितवन्तः खलु तथैव अस्ति यद् वयं पठितवन्तः तथा एव अग्रे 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 वयं गच्छन्तः स्मः शङ्का अस्ति चेत् पृच्छतु चिन्ता नास्ति परन्तु चैट बॉक्स मध्ये स्थापयन्तु किञ्चित् चैट बॉक्स मध्ये अनन्तरमपि उत्तरं मिलितुं शक्नोति अन्ते अपि दातुं शक्नुमः पुनः अस्माकं यदा पञ्चमदिनाङ्के तु वर्गस्य समापनं भवति परन्तु भविष्यति परन्तु एकदिनम् आहत्य 7-8 होरा वयम् ऑनलाइन स्थापयामः भवन्तः आगच्छन्तु प्रश्नान् पृच्छन्तु समाधानं कुर्वन्तु तथा सर्वं शक्यते अत्र बहवः इतोपि कारणम् अस्मात् अपि श्रेष्ठाः जनाः सन्ति ते अपि आगच्छन्ति चिन्ता नास्ति येषाम् उत्तराणि वयं न जानीमः तेषाम् उत्तराणि अन्ये अपि दातुं शक्नुवन्ति अग्रे अग्रे आञ्जनेयः अस्ति सीता अस्ति आञ्जनेयः अङ्गुलीयकं ददाति आञ्जनेयः सीतायाः कृते अङ्गुलीयकं ददाति पिता पिता पुत्र्याः कृते पुत्री अस्ति पिता पुत्र्याः कृते उपायनं ददाति पिता पुत्र्याः कृते उपायनं ददाति रमेशः रमेशः सीतायाः कृते मधुरं ददाति रमेशः शिक्षिकायाः कृते सुधाखण्डं ददाति रमेशः वैद्यायाः कृते धनं ददाति अहं नर्तक्याः कृते आभरणं ददामि नर्तक्याः कृते आभरणं ददामि अहं गीतायाः कृते कन्दुकं ददामि
अहं सुशीलायाः कृते उपनेत्रं ददामि। हरि ओम। स्लाइड कृपया पृष्ठ करो। अस्तु। रामायणम् अस्ति खलु? रामायणं मूलरामायणं संस्कृते अस्ति। केन लिखितं? वाल्मीकि महर्षि। मिट् स्थापयन्तु। वाक्यं शृणोतु। महर्षि वाल्मीकिः तपन्जी मिट् करोतु। महर्षि वाल्मीकिः रामायणं लिखितवान्। महर्षि वाल्मीकिः रामायणं लिखितवान्। महर्षि वाल्मीकिः रामायणं लिखितवान्। अहं लेखनरत्नमन्युषा पुस्तकं पठामि। अहं पुस्तकं पठामि। प्रमोदः पुस्तकं पठति। अहं पुस्तकं पठामि। अन्तिमम्। अहं पुस्तकं पठितवान्। दूरवाणी आगता। हरि ओम, नमो नमः। कथमस्ति महोदय? अस्तु। अहम् अनन्तरं वार्तां करोमि। अहं सम्भाषणं कृतवान्। अहं दूरवाण्या सम्भाषणं कृतवान्। अहं लेखनकार्यं करोमि। लेखनी अस्ति, अहं लेखनकार्यं करोमि। इदानीं पश्यतु, लेखनकार्यं कृतवान् अस्मि। अहं लेखनकार्यं कृतवान्। अहं मध्याह्ने भोजनं कृतवान्। अहं चतुर्वादने चायं पीतवान्। अहं प्रातःकाले स्नानं कृतवान्। अहं राकेश चिन्तयतु। चतुर्वेदी महोदय, भवतः नाम वदतु शीघ्रं। चतुर्वेद भवान् जानाति, नाम वदतु। चतुर्वेदी। नाम वदतु, तत्तु भवतः उपनाममस्ति। नाम एव चतुर्वेदी। एवं वा। धन्यवादः। तपन महोदय नगरं गतवान्। तिष्ठतु। माता प्रातःकाले वस्त्राणि प्रक्षालितवती। अहं भोजनपात्रं प्रक्षालितवान्। अहं मालां निष्कासयामि। पश्यतु, इदानीं मालां निष्कासन् अस्मि खलु। अहं मालां धृतवान्। अहं दूरवाणी कोशे स्थापितवान्। अहं धनं कोशे स्थापितवान्। अहं धनं कोशात् निष्कासितवान्। अहं दूरवाणी कोशात् निष्कासितवान्। अवगतम्? भूतकालं। शान्ति भाई एकं वाक्यं वदतु, अन्म्यूट् कृत्वा। अहं भूमानिता भगवद भाषा पुस्तकं पठितवान्। एक्सीलेंट, उत्तमा। हिब्रू भाषायाः कथा अस्ति, पश्यतु। एका भगिनी अस्ति खलु अत्र इस्राएल् देशस्य। हिब्रू भाषा इस्राएल् देशस्य 1800 वर्षाणि हिब्रू जनाः स्वस्य देशे न आसन्। ते सम्पूर्ण विश्वे आसन्,
परंतु यह कोऽपि रात्रौ शयनात् पूर्वं मिलति स्म तदा वदति स्म श्वः मिलामः कुत्र एरुशलेम मध्ये मिलामः इति तेषां संकल्पः आसीत् 1800 वर्षाणि 1800 वर्षाणि यावत् तेषां भाषा नासीत् तेषां देशः अपि नासीत् परन्तु प्रतिदिनं रात्रौ ते संकल्पं कृत्वा गृहे जना कुटुम्बजना शयनं कुर्वन्ति स्म तदा वदन्ति स्म श्वः प्रातःकाले एरुशलेम मध्ये मिलामः इति तेषां संकल्पना 1800 वर्षाणि यावत् ते प्रतिदिनं संकल्पं कुर्वन् अन्ततो गत्वा इस्रायेल् इदानीम् अत्यन्त लघुदेशः परन्तु कस्यापि कुदृष्टि तस्य देशस्य उपरि न भवितुमर्हति तादृशः सामर्थ्यशाली देशः कारणं प्रत्येक जनः तत्रत्य सः देशभक्तः अस्माभिः सर्वे अपि देशभक्ताः वयं सर्वे देशभक्ताः स्म एव राष्ट्रभक्ताः अपि स्मः वयं तदा एव अस्माकं जीवनं यदि देशः न भविष्यति तदा अस्माकं का गतिः भविष्यति तथा अस्माभिः चिन्तनीयम् उत्तमं श्रीधर भट्ट महोदय वदतु एकं वाक्यम् अहं श्वः गृहकार्यं कृतवान् किन्तु न प्रेषितवान् न अहं यः गृहकार्यं कृतवान् इति वदतु यः कृतवान् श्वः तु आगमिष्यति खलु यः कृतवान् ह्यः अहं ह्यः ओन्ली ऐ टोल्ड ह्यः गृहकार्यं कृतवान् किन्तु न प्रेषितवान् ओ किमर्थं न प्रेषितवान् भो अग्रे सुशीलेन्द्र वदतु अहं सप्तककार ऑडियो फाइल अपलोड कृतवान् एक्सीलेंट नवीन वदतु I will say नवीन वदतु एकं वाक्यं वदतु अहम् अद्य अपराह्न भोजनं कृतवान् परन्तु भवतः ध्वनि तथा न आगच्छति यथा भोजनं कृतवान् सुजाता भगिनी वदतु एकं वाक्यं म्यूट करो अहम् अद्य क्षीरं पीतवती अस्तु अस्तु श्रीलिंग शब्दम् अनन्तरं वयं चिन्तयामः किञ्चित् चैतन्य महोदय वदतु एकं वाक्यम् अहम् अद्य सायं चतुर्वादने चायं पीतवान् रोहन दीक्षित महोदय वदतु एकं वाक्यम् अहं सार्धसप्तवादने उत्थितवान् शंकर महोदय वदतु अहं यः गृहकार्यं कृतवान् आयुष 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 चतुर्वारं लिखितवान् परन्तु एकवारमेव वदतु आयुष हनुमान जी श्री लक्ष्मणस्य कृते संजीवनी नीतवान् ओहो एक्सीलेंट पश्यतु पश्यतु एतादृशान् वाक्यान् पठन्तु सन्न्यासराव वदतु वाक्यम् अनन्तरं दत्तारामजी अहं प्रातःकाले 5 वादने जागृतवान् जागरणं कृतवान् इदानीं पश्यतु चारुशीला भगिनी वदतु अहं संस्कृतभारतीयाः पुस्तकं स्वीकृतवान् क्रयतवान् स्वीकृतवती इदानीं पश्यतु पुल्लिङ्गे भवति चेत् वान् गतवान् कृतवान् खादितवान् पीतवान् नीतवान् अनीतवान् प्रेषितवान् पुत्रः पत्रं प्रेषितवान् अहं पत्रं प्रेषितवान् इदानीं स्त्रीलिङ्गनिमित्तं सुजाता भगिनी प्रातःकाले व्यायामं कृतवती चारुशीला भगिनी संस्कृतभारत्याः पुस्तकं कृतवती गायत्री भगिनी अद्य निद्रा न कृतवती गायत्री भगिनी अद्य निद्रा न कृतवती दुर्गा पाठक भगिनी इदानीं पर्यन्तं पञ्जीयनं न कृतवती इदानीं पर्यन्तं पञ्जीयनं न कृतवती एतादृशानि वाक्यानि मधु भगिनी प्रतिदिनं रसगोलकं न खादति मंशा भगिनी उपनेत्रं धृतवती मधु भगिनी प्रतिदिनं रसगोलक न
क्षम्यतां मधु भगिनी रसगोलकं न खादितवती सुनीता भगिनी सम्यक् संभाषणं श्रुतवती अनिता भगिनी सम्यक् भाषणं कृतवती वितस्ता भगिनी सम्यक् क्रीडां कृतवती प्रतीक्षा भगिनी सम्यक् ताडनं कृतवती पवित्रा भगिनी सम्यक् गायनं कृतवती दीक्षा भगिनी सम्यक् उपनेत्रं धृतवती कृतवती धृतवती प्रक्षालितवती माता वस्त्राणि प्रक्षालितवती वाक्यानि वदन्तु एकमेकं वाक्यं वदन्तु कः वदति नामानि लिखतु मानस वदतु एकं वाक्यम् अहं वदामि अनिता भगिनी वदतु मम माता सम्यक् भोजनं कृतवती सम्यक् भोजनं पाचितवती हा सुजिता रत्ना शमंता महोदय हरिजन हरिशंकर महोदय ना अहं महोदय म्यूट म्यूट केवल हरिशंकर महोदय वदतु हरिशंकर महोदय अनम्यूट कृत्वा वदतु कृपया हरिशंकर महोदय हरिशंकर महोदय जी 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 वदतु हाँ अहम यह दिवसे चतुर्काकः कथा लिखितवान् एक्सेलेंट के कथां लिखितवन्तः जरा वदन्तु भैया एकवारं हस्तमुन्नयतु अहं स्क्रीन् पश्यामि के यः लेखनकार्यं कथां लिखितवन्तः एकवारं पश्यामि मनीषा भगिनी लिखितवती एक फस्ट् स्क्रीन् तः आगच्छामि एकवारं का लिखितवान् हस्तमुन्नयतु येन कथा लिखिता शांति महोदय अस्ति दुर्गा भगिनी अस्ति विनोद कुमार जी अस्ति अन्य न लिखितवती दंडं मिलिष्यति उमा भगिनी लिखितवती क्षम्यताम् उमा भगिन्याः नाम न स्वीकृतवान् अहं क्षम्यताम् अनन्तरं विनोद महोदय अपि न लिखितवान् आकाश जी अपि न लिखितवान् वितास्ति न लिखितवती किमर्थं न लिखितवन्तः सर्वेभ्यः दण्डः दीयते अद्य भवतां सर्वेषां गृहे वयं सर्वे आगत्य रात्रौ भोजनं कुर्मः सम्यक् पाचनं कुर्वन्तु मधुरम् इत्यादिकं सर्वं स्थापयतु तत्र सर्वेभ्यः भोजनं कारयतु अस्तु इदानीं वाक्यानि वदन्तु आं महोदय विनोद महोदय वदतु विनोद महोदय अहं संस्कृत व्याकरणं पठितवान् शमन्तः श्रीकृष्णः अर्जुनस्य कृते भगवद्गीताम् उक्तवान् सम्यक् राजीव महोदय मम पुत्री प्रतिदिनं 6 वादने गायनं करोति अद्य 6 वादने गायनं कृतवती मानस अहं संभाषणस्य कृते मम नाम लिखितवान् एक्सीलेंट सुब्रमणी महोदय अहं पठनस्य कृते विद्यालयं गतवान् कुडे महोदय विवेक महोदय अहम् उपनेत्रं स्थापितवान् उपनेत्रं धृतवान् यस कृष्णन महोदय एकवारं महोदय सायंकाले चतुर्वादने विष्णु सहस्रनामं पठितवान् ओ जयतु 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 अत्यंत उत्तमम् अन्तिमं रंगराजन महोदय एकवारं महोदय अहं प्रातःकाले मन्दिरं गतवान् एक्सीलेंट अस्तु इदानीम् अग्रे चलामः ज्ञातवन्तः खलु कृतवान् कृतवती गतवान् गतवती एकवारं महोदय एकवारं भगवद्गीता अर्जुनस्य कृते कृष्णः उक्तवन्तः खलु उक्तवान्
शक्यते उक्तवान् उक्तवन्तः किम् अस्ति संस्कृते उक्तवान् इति अपि आदरात्मकः एव पदमस्ति आदरात्मकमेव पदमस्ति कुत्रचित् परन्तु केचन विद्वांसाः बहुवचनस्य प्रयोगं कुर्वन्ति मान्याः श्रीमन्ताः तथा प्रयोगं कुर्वन्ति भवान् भवान् प्रमोदः भवान् रोहनः भवन्तः आगच्छन्तु भवान् आगच्छतु अपि सम्मानजनकमेव भवान् आगच्छतु भवती आगच्छतु परन्तु परन्तु तत् अनुत्तमं नास्ति उत्तममेव धन्यवादाः इदानीं भगिनी पृच्छतु महोदय कालिदास रघुवंश लिखितवान् सम्यक् भगिनी अत्युत्तमं कालिदास अग्रे चलामः स्लैड्स् स्वीकुर्मः इदानीं ज्ञातं खलु पुल्लिङ्गम् अस्ति चेत् लिखितवान् खादितवान् कृतवान् गतवान् पीतवान् अग्रे प्रवेश जी आगतवान् खलु प्रवेश महोदय एकवारं भवान् प्रतिदिनं सर्वेषाम् एकवारं भगिनी कृपया एतत् करोतु प्रतिदिनं प्रवेश महोदय सर्वेषां स्वागतं करोति अद्य वयं सर्वे मिलित्वा तस्य महोदयस्य स्वागतं कुर्मः कारणं कुत्रचित् मार्गे सः बाधितः आसीत् परन्तु समयेन भवतां वर्गनिमित्तं सः अतीव शीघ्रतया यत् कार्यं तस्य आसीत् तदा अर्धमेव स्थगयित्वा पुनः शिबिरार्थम् आगतवान् महान् शिक्षकाः उत्तमं परिश्रमं कुर्वन्ति एव प्रवेश जी मयूरी भगिनी सम्यक् एव परिश्रमं कुर्वन्तु द्वौ अपि अस्तु इदानीं चालयन्तु प्रवेश जी अस्ति खलु भवान् भवान् ओके क्लियर् अस्ति अस्तु अस्तु जलं वलं सर्वं पिबतु सुखेन उपविशतु चिन्ता नास्ति अस्तु व्यासः महाभारतं लिखितवान् कृष्णः नवनीतं खादितवान् रामः वनं गतवान् सः चायं पीतवान् बालकः पठितवान् बालकः खादितवान् बालकः क्रीडितवान् राघवः पतितवान् रमेशः नीतवान् राजेशः पीतवान् छात्रः लिखितवान् शिक्षकः गतवान् शिक्षकः मिलितवान् युवकः हसितवान् अध्यापकः दत्तवान् छात्रः पृष्टवान् शिक्षकः त्यजति त्यक्तवान् बालकः स्मृतवान् अहं करोमि अहं कृतवान् अहं शृणोमि अहं श्रुतवान् अहं जानामि अहं ज्ञातवान्
अहं पश्यामि, अहं दृष्टवान्, अहं पृच्छामि, अहं पृष्टवान्, अहम् उपविशामि, अहम् उपविष्टवान्, अहम् उत्तिष्ठामि, अहम् उत्थितवान्। इदानीं स्त्रीलिङ्गः। One doubt, Mayuri madam. आं भगिनि वदतु। For aham pashyami, aham drushtavan. So, like, can we do even drushtayami, or is it pashyami and drushtavan? भिन्न अर्थ द्वयोर्मध्ये कः भेदः इति सा पृच्छति। उत्तरं ददातु, भवती वदतु। पश्यामि, अहं दृष्टवान् इति वा? न। आम्। हरि ओम, किं भगिनी एकवारं प्रश्नं करोतु। स्लाइड बै करोतु, स्लाइड बै। I was wondering whether we can do drushtayati or पश्यतु। हरि ओम, पश्यतु। दूरवाणी अस्ति खलु, दूरवाणी। अहं दूरवाणी पश्यामि, अहं दूरवाणीं पश्यामि, अहं दूरवाणीं दृष्टवान्। चलचित्रम् आगच्छति, ऊरी इति चित्रपटम् अस्ति, चिन्तयतु। ऊरी द सर्जिकल स्ट्राइक इति चित्रपटम् अस्ति। अहं यदा मॉल मध्ये गच्छामि, थिएटर मध्ये गच्छामि, अहम् उपविष्टवान् अस्मि, अहं चित्रपटं पश्यामि। अहम् ऊरी चित्रपटं पश्यामि। अनन्तरं चित्रपटं समाप्तम्, अहं गृहम् आगतवान्, अहम् ऊरी चित्रपटं दृष्टवान्। अहं पश्यामि, मधुमाते न लिखतु। अहं भगिनीं पश्यामि, अहं भ्रातरं पश्यामि, अहं मातरं पश्यामि, पितरं पश्यामि, अहं सर्वेभ्यः पश्यामि, अहं सर्वेभ्यः दृष्टवान्। सर्वेभ्यः दृष्टवान्, चित्रपटं दृष्टवान्, चलचित्रं दृष्टवान्, अहं पश्यामि, अहं दृष्टवान्। स्पष्टं वा? का भगिनी आसीत्? का भगिनी? आम्, अस्तु। अग्रे स्लाइड। इदानीं स्त्रीलिङ्ग। युवती पुस्तकं पठितवती, युवती पुस्तकं पठितवती। बालिका निद्रां कृतवती, बालिका निद्रां कृतवती। सा देवालयं गतवती, एषा क्षीरं पीतवती, एषा क्षीरं पीतवती। बालिका पठति, बालिका पठितवती। महिला खादति, महिला खादितवती। राधा क्रीडति, राधा क्रीडितवती। बालिका पतति, बालिका पतितवती। छात्रा नयति, छात्रा नीतवती। युवती पिबति, युवती पीतवती। छात्रा लिखति, छात्रा लिखितवती। युवती गच्छति, युवती गतवती। नारायणी मिलति, नारायणी मिलितवती।
शिक्षिका हसति शिक्षिका हसितवती बालिका ददाति बालिका दत्तवती छात्रा पृच्छति छात्रा पृष्टवती युवती त्यजति युवती त्यक्तवती बालिका स्मरति बालिका स्मृतवती अहं करोमि अहं कृतवती अहं शृणोमि अहं श्रुतवती अहं जानामि अहं ज्ञातवती अहं पश्यामि अहं दृष्टवती अहं पृच्छामि अहं पृष्टवती अहम् उपविशामि अहम् उपविष्टवती अहम् उत्तिष्ठामि अहम् उत्थितवती। एक निमिष स्लाइड मयूरी मैडम I have one question. आं भगिनी वदतु। In earlier slide, like you have shown that Pashami, but it's written. There is some error. Yeah, please ignore it. It needs some correction. एकः प्रश्नः अस्ति। आं भगिनि। वयम् इदानीं देवालयम् इति द्वितीया विभक्ति उपयोजनं कुर्मः कुर्मः देवालयम् देवालयं गतवती द्वितीया विभक्ति निश्चयेन पृष्ठे करोतु स्लाइड्स् आं महोदय एकमेकं वाक्यं सर्वैः वक्तव्यं यस्य नाम अहं स्वीकरोमि तेन वक्तव्यम् अत्र अद्य IIT इन्दोरस्य निदेशक महोदय अपि आगतः अस्ति इति मया ज्ञातमस्ति। नीलेश जैन महोदय अस्ति वा? नीलेश जी सा नागच्छति इति अहं मन्ये महोदय। न आगतवान् वा? न आगतवान् अत्र नास्ति। अद्य निदेशक महोदयः न आगतवान् वर्गे न आगतवान् ज्ञातं खलु। चारुशिला भगिनी प्रश्नं पृष्टवती इदानीं भवती प्रश्नं कृतवती खलु। प्राजक्ता भगिनी प्रश्नं कृतवती अवगतं। सुजाता भगिनी मौनेन स्थितवती सुब्रमणी महोदय इदानीं चायं पीवति चायं पीतवान्। वाक्यानां रचनम् अस्माभिः करणीयम्। एकं वाक्यं कथं शक्यते ज्ञातवन्तः खलु। करोति कृतवान् अहं क्रियापदं वदामि भवन्तः तस्य गतवान् कृतवान् इति वदन्तु। पुल्लिङ्गमध्ये करोति कृतवान् गतवान् गतवान् पठितवान् प्रक्षालितवती नीतवती गच्छति आगच्छति नयति नीतवती कृणोति क्रीडवती
ताडयति तर्जितवती करोति कृतवती स्पष्टं स्पष्टं अग्रे चलामः अग्रे चलामः अग्रे चलामः एकदम 5 लाख हरि ओम हरि ओम हाँ बालकः प्रवेश जी एकः बालकः प्रवेश जी प्रवेश जी प्रवेश अस्ति वा प्रवेश प्रवेश जी अस्तु अस्तु चालेल बालकः न आगतवान् आगतवान् अस्ति किञ्चित् म्यूट् करोतु सुशीलेन्द्र म्यूट् करोतु एकः बालकः वृक्षः एकः वृक्षः बालिका एका बालिका एका बालिका स्थालिका एका स्थालिका पुष्पम् एकं पुष्पम् एकं पुष्पं फलम् एकं फलम् एकं फलम् इदानीं पश्यन्तु एकः बालकः एका बालिका एकं पुष्पम् एकः वृक्षः एका स्थालिका एकं फलम् एकः बालकः एकः वृक्षः एकः गायकः एकः नायकः एकः शिक्षकः एकः छात्रः एका बालिका एका स्थालिका एका छात्रा एका शिक्षिका एका महिला एका वैद्या एका गायिका एकं पुष्पम् एकं फलम् एकं कन्दुकम् एकम् उद्यानम् एकं भवनम् एकं पुस्तकम् स्पष्टमस्ति वा? या स्पष्टं स्पष्टं इदानीं पश्यन्तु बालकः बालकः बालकद्वयं वृक्षः वृक्षः वृक्षद्वयं बालिका बालिका बालिकाद्वयं स्थालिकाद्वयं पुष्पद्वयं फलद्वयं स्पष्टं? या स्पष्टं भगिनि आम् आचार्य One second. No, what is the difference between dvayam and droyam? द्वयं No, you said balaka dvayam vriksha
Dvayam or Dvayam? No, it is Dvayam, Mahoday. Oh, it is Dvayam. Dvayam. I heard it as, sorry. Okay. अस्तु. कति बालकाः सन्ति? कति बालकाः सन्ति? त्रयः बालकाः सन्ति. कति वृक्षाः सन्ति? त्रयः वृक्षाः सन्ति. वृक्षाः सन्ति. कति बालिकाः सन्ति? तिस्रः बालिकाः सन्ति. तिस्रः स्थालिकाः. तिस्रः. त्रीणि पुष्पाणि. पुष्पाणि. यदि त्रयं बालिकाः इत्युक्ते समीचीनं वा नास्ति? न न त्रयं बालिकाः बालिकात्रयं वदतु. बालिकात्रयं बालिकात्रयम् अपि समीचीनं शक्यते. धन्यवादः महोदय. अस्तु अग्रे गच्छामः. कति बालकाः सन्ति? चत्वारः बालकाः सन्ति. चत्वारः वृक्षाः सन्ति. कति बालिकाः सन्ति? चतस्रः बालिकाः सन्ति. चतस्रः स्थालिकाः सन्ति. कति पुष्पाणि सन्ति? चत्वारि पुष्पाणि सन्ति. चत्वारि फलानि सन्ति. महोदय ये जो हमने अभी जो प्रयोग किया, तो क्या ये सही यह कहना उचित होगा कि यदि बालक का द्वयम लिखते हैं तो संति का जरूरत नहीं पड़ता, मतलब वो अपने आप में एक संपूर्ण वाक्य है, और जैसे चत्वारः बालका है तो उसमें संति मतलब जो इज या जो हम वर्ब बोलते हैं उसका जरूरत पड़ेगा. क्या यह कहना उचित है? मेरी समझ उचित है या गलत हूं मैं? देवांग महोदय पश्यतु, अत्र संभाषणवर्गे प्रायः 1200 तादृशानि पदानि सन्ति. येषाम् अभ्यासं कृत्वा अस्माभिः संस्कृत क्षेत्रे अस्माकं प्रवेशः अस्ति. अत्र संस्कृतम् अत्यन्तं सरलतया पाठ्यते. चत्वारः बालकाः अथवा पृष्ठे करोतु कृपया बालकद्वयं. बालकद्वयम्. इदानीम् एकमेव पदं योज्यते चेत् बालकद्वयम् इति वदति चेत् शास्त्रोक्तरीत्या इदमपि सम्यक् एव. यथा संस्कृतव्याकरणं यथा अस्ति तथा एव इदं पदमस्ति. संधि इदानीं सम्भाषणात् परम् अस्माभिः किञ्चित् विभक्ति अध्ययनं करणीयं. विभक्ति अनन्तरं संधि अनन्तरं कारकम्. एतादृश किञ्चित् यद् सरलतः कठिनं यद् अस्ति नोन् टु अन्नोन् वयं गच्छामः. तदा यदि वयं चिन्तनं कुर्मः चेत् अत्यन्तं लाभकरम्, अत्यन्तं सुष्ठुः. इदानीमेव वयं सर्वं चिन्तयामः चेत् पश्यतु, भवान् शिशुकक्षायां भवता प्रवेशः जातः. भवन्तं यदि 10वीं कक्षायां यः पाठ्यक्रमः अस्ति तत् पाठ्यते चेत् यद्यपि भवान् तत् पाठं स्वीकर्तुं भवता गति स्थितिः अस्ति, चिन्ता नास्ति, परन्तु अन्ये तस्यां कक्षायां ये छात्राः सन्ति अन्ये तेषां गतिः तादृशी अस्ति चेत् वयं गन्तुं शक्नुमः. उदाहरणार्थं पंडित कौटिल्यः, स्लाइड् बहिः करोतु. एकः 5-6 वर्षपूर्वम् एकः लघुबालकः कौटिल्य पंडित इति तस्य नाम. सः दूरदर्शने आगत्य यः कोऽपि यं कमपि प्रश्नं यदि तस्मै करोति चेत् अनुक्षणम् उत्तरं ददाति. कस्य राजधानी, अस्य देशस्य राजधानी
का, तस्य देशस्य राजधानी का, तस्य नाम किं, तत् सर्वं वदति। कारणं तस्य बुद्धिः तादृशी तीक्ष्णा, तादृशा विरला एव भवन्ति। आद्य शङ्कराचार्य वर्याः ते तु नववर्षीयाः एव आसन्। मण्डनमिश्रेण सह सम्भाषणं, वेदान्तस्य सम्भाषणं कृतवन्तः। तादृशाः तु विरला एव। परन्तु सामान्यतः अस्माकं पाठ्यक्रमस्य निर्माणं सर्वेषां या स्थितिः अस्ति, यः स्तरः, तस्मात् स्तरात् अस्माभिः अग्रे गन्तव्यं। विचित्रता अस्ति। यः शयनं करोति तं वयं साक्षात् वदामः वा भवान् धावनं करोतु, नैव शक्यते। यः शयनं करोति तं वदामः भवान् उत्तिष्ठतु, उपविशतु, जागरणं करोतु आदौ। यः जागरणं करोति तं वदामः भवान् उपविशतु। यः उपविष्टः अस्ति तं वदामः भवान् उत्तिष्ठतु। यः उत्तिष्ठति तं वदामः भवान् स्वस्य पादान् तत्रैव चालयतु, मितक्कालं करोतु। यः मितक्कालं करोति तं वयं वदामः भवान् प्रचल करोतु, किञ्चित् गच्छतु, चलनस्य आरम्भं करोतु। यः चलनं भवति तं वदामः भवान् धावनं करोतु। यः धावनं करोति तं वदामः भवान् किञ्चित् क्षिप्रचलं करोतु, शीघ्रधावनं करोतु। यथा स्तरः ततः वयम् अग्रे गच्छामः। भवान् यः प्रश्नः कृतवान् सम्यक् एव, परन्तु अयं व्याकरणस्य विषयः अग्रे वयं पठामः। यदा इदानीं भवान् एकाकी एव अस्ति, यदा वयं 6 दिनाङ्के तद् आन्लैन् मध्ये भवामः, तदा भवान् अयं प्रश्नम् उपस्थापयतु, तत्र तस्य उत्तरं दीयते, चिन्ता नास्ति। परन्तु अत्र यदि वयं तथैव पुनः कुर्मः चेत् अन्येषां कृते किञ्चित् उपरिष्टात् गच्छति, पुनः समस्या उच्यते। अग्रे भगिनी भवान् देवाङ्ग महोदय, भवता समाधानं जातं वा? हाँ जी, हाँ जी। आम न खादतु तावदेव, रुग्णः भविष्यति वर्षाकालः। कति बालकाः सन्ति? 5 बालकाः सन्ति। 5 बालकाः सन्ति। बालकाः 5 वृक्षाः सन्ति। 5 वृक्षाः सन्ति। 5 बालिकाः सन्ति। 5 स्थालिकाः सन्ति। 5 पुष्पाणि सन्ति। 5 फलानि सन्ति। सर्वेषां मुखं पश्यतु इदानीं। अद्भुतम् इतः एव निष्कास्य खादामि वा? अद्भुतम् अद्भुतम् अद्भुतम्। किमस्ति? पायसम्। पोळिका। नूतनशब्दः दत्तः, ई पायसं। पर्पटः, अवलेहः। ई पायसम्, ई पोळिका, अन्नं, रोटिका, पर्पटः, अवलेहः, घृतम्, व्यञ्जनं, तक्रं, क्वथितं, सारः, शष्कुली, इडलिका, वटकं, डोसा, उपसेचनम्। मयूरी भगिनी सर्वेभ्यः यच्छन्ती अस्ति भोजनं। भवन्तः स्वीकुर्वन्तु शीघ्रं शीघ्रं खादन्तु। अस्माकं शिक्षिका पश्यतु, अस्माकं शिक्षिका सर्वेषां कथम् अवधानं चिन्तनं करोति, सा अपि चिन्तयति। एते प्रातःकालात् कार्यालयम् आगच्छन्ति वा महाविद्यालये आगत्य पठन्ति, सायङ्काले बुभुक्षिता भवन्ति। तदर्थम् अद्य सा सम्यक् निर्माणं कृत्वा स्थापितवती अस्ति। अहम् इदं सर्वं पश्यामि, बुभुक्षा अस्ति। बुभुक्षा आगता। स्वीकरोतु भगिनी। पृथुकः, पुरिका,
नवनीतं दधि नारिकेलं तैलं चाकलेहः गुडः अद्भुतम् अद्भुतं भोजनं सर्वे अद्भुतं भोजनं सर्वे तोषि सर्वे उदरं पूर्णं जातं खलु विवेक जातं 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 अद्भुतम् अस्तु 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 इदानीं निद्रम् आनयति निद्रा आगच्छति चिन्ता अग्रे अग्रे अत्र शङ्का अस्ति वा कापि शङ्का अस्ति वा एकः बालकः इदानीं किञ्चित् रैपिड् फायर् कुर्मः 5 निमेषाः रैपिड् फायर् इदानीं पुल्लिङ्गशब्दानां एकः बालकः एकः नायकः एकः गायकः एकः शिक्षकः एकः अध्यापकः एकः गायकः इति नान् स्टाप् वक्तव्यं 10 वाक्यानि वक्तव्यानि एकः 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 अ उ चाचु टाटु पीपु किमपि न करणीयं विनोद कुमार महोदय कैन यू रेडी भवान् सज्जः तिष्ठतु वदतु एकः बालकः एकः शिक्षकः एकः गतं शान्तिभाई एकः मयूरः एकः रक्षकः एकः शासकः एकः पर्यवेक्षकः एकः मरीचः पञ्चेव जातं 10 वाक्यानि तपन् म्यूट् करोतु शान्तिभाई महोदय एकः बालकः एकः वैद्यः एकः चषकः एकः गतानुगतिको लोगो हरिशंकर महोदय शीघ्रं वदतु हरिशंकर महोदय शीघ्रं समय गच्छति शंकर महोदय वदतु शंकर महोदय अन्म्यूट् करोतु वदतु एकः वृक्षः एकः शिक्षकः एकः वैद्यः एकः अभियन्ता एकः रक्षकः एकः गृहं गड़बड़ नपुंसकलिंगे गत्वा पुल्लिंग कृष्णन् महोदय अन्म्यूट् एकः बालकः एकः वैद्यः एकः शिक्षकः एकः चारुशिला भगिनी एकः वैद्यः एकः शिक्षकः एकः चमसः एकः चषकः अन्यम्यूट् कुर्वन्तु भगिनी चमस अनन्तरम् एकः चषकः एकः बालकः वदतु एकः आसन्दः गतं मूर्ति महोदय महोदय एकः पंडितः एकः सुब्रह्मण्यः एकः सुशीलेन्द्रः एकः शङ्करः एकः हरिः एकः विनोदः एकः तपनः एकः मुरलीकृष्णः एकः आयुषः एकः प्रवेशः एकः एषः रामः एकः तिष्ठतु फनी ताल्लूरी भगिनी अन्म्यूट् करोतु देवी अहं वदामि का भवति न आं तु इदानीं फनी ताल्लूरी भगिनी अस्ति वा फनी भगिनी विवेकः वदतु अहं वदामि न भगिनी न विवेकः किं भवान् कस्मिन् लोके अस्ति विवेक जी आमां कस्मिन् लोके अस्ति अन्यः के वदन्तः सन्ति महोदय क्षम्यतां महोदय क्षम्यतां पश्यतु हमारी जेल में सुरंग केचन जना आगत्य केवल अत्र आगत्य उपस्थितिं दर्शयन्ति मिट् कुर्वन्ति वीडियो आप् कुर्वन्ति सुखेन शयनं कुर्वन्ति आनन्दं कुर्वन्ति अन्यत् किमपि नास्ति नास्ति महोदय परंतु भैया हमारी जेल में सुरंग ना हम तो अंग्रेजों के जमाने के जेलर हैं सौरभ वदतु सौरभ पश्यतु चिंतक महोदय आम महोदय चैट बॉक्स मध्ये अद्य चिंतक महोदय
चिन्तक महोदय पश्यतु पश्यतु राजेन्द्रन महोदय मूर्ति महोदय अनम्यूट करो। पश्यन्नस्मि महोदय पश्यन्नस्मि अहं। सुनील रोहित 993651 बाला श्रीपदा अहं वदामि। आं महोदय अहं वदामि। एकः चषकः, एकः बालकः, एकः आसन्दः, एकः चमसः, एकः छात्रः, एकः शिक्षकः, एकः सैनिकः, एकः वैद्यः, एकः तन्त्रज्ञः, एकः सङ्गणकः। उत्तमम् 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 उत्तमं। सङ्गणकम् इति नपुंसकलिङ्ग शब्दः भवति। मधु भगिनी शीघ्रं वदतु। अहं वदामि। मधु भगिनी न तिष्ठतु। एका एका इति पदस्य प्रयोगं करोतु। मधु भगिनी 20 वाक्यानि वदतु। प्रतीक्षा तिष्ठतु प्रतीक्षा तिष्ठतु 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 तिष्ठतु। मधु भगिनी 20 वाक्यानि। एका बालिका, एका स्थालिका, एका वैद्या, एका शिक्षिका। गडबड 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 गडबड। अक्षता भगिनी वदतु 20 वाक्यानि 20 वाक्यानि। एका बालिका, एका स्थालिका, एका शिक्षिका, एका वैद्या, एका उत्पीठिका, एका कपाटिका, मधु, एका प्राजक्ता, एका चिल्का, एका वितास्ति, एका विजयश्री, एका मयूरी, एका प्रतीक्षा, एका ज्योत्स्ना। वदतु कति सन्ति अत्र स्क्रीन् उपरि भगिन्याः? अय्यो राम किं करोति? विजयश्री भगिनी वदतु। एका अनिता, एका सुजाता, एका मधु, एका विवेक, एका विवेक नास्ति, एका गायत्री गायत्री, एका गायत्री, एका भारती, एका चिल्का। अस्तु अस्तु। प्रतीक्षा प्रतीक्षा भवती। प्रतीक्षा भगिनी। महोदय एका छात्रा, एका बालिका। नकल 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 अधमा पश्यतु स्क्रीन् पुरतः स्थापयतु। अरे नकल अपि करणीयं चेत् एवं स्थापनीयं पुरतः स्थापनीयं। नकल अपि करणीयं चेत् पुरतः एवं पश्यतु। अत्र पत्रकमस्ति खलु एवं स्थापनीयम्। अस्तु ज्ञातवन्तः खलु? एकं पत्रम्, एकं व्यजनम्, एकं द्वारम्, एकं पुष्पम्, एकम् उद्यानम्, एकं मन्दिरम्। यद् लिङ्गं यद् वचनं सा च विभक्ति विशेषणस्य। तद्लिङ्गं तद्वचनं सा च विभक्ति विशेषस्य। ज्ञातवन्तः खलु? एकः बालकः, एकः शिक्षकः, एका शिक्षिका, एका दूरवाणी, एका भगिनी, एका गृहिणी, एका देवी, एका अवगतम्? एकं पुष्पम्, एकं तोयम्, एकम् आम्रफलम्, एकं रसगोलकम्, एकं मधुरं मित्रम्। ज्ञातवन्तः खलु? एकं नपुंसकलिङ्गम्। एका, एकः, एका, एके, एकम्, एकः, एका, एकम्। इदानीं वयं द्वितीया विभक्ति पठनेन किञ्चित् क्लेशः भवति। तदा किं कृतवन्तः? बालकः बालकः, बालकद्वयं, हस्तः हस्तः, हस्तद्वयं, हस्तद्वयं, लेखनी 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 द्वयं, भगिनी द्वयं, बालिका द्वयं, पुष्पं द्वयं। न तो किं भविष्यति? द्वौ बालिकौ, द्वौ बालकौ, द्वे बालिके, द्वे पत्रे, द्वे फले। कठिनम्। अनन्तरं पठामः। इदानीम् उदाहरणार्थं
प्रतीक्षा भगिनी जेरोक्स् अन्य सर्वे मिड् भवन्तु इदानीं हे महापुरुषौ तिष्ठतु प्रतीक्षा भगिन्याः कृते प्रश्नः अस्ति मिड् भवन्तु कृपया क्या हुआ अरे फोन पे काहे बात कर रही भाई ए दुर्गे का अस्ति एषा भगिनी अस्तु इदानीं प्रश्नः अस्ति मम भवत्सु यः अत्यन्त चारुशिला भगिनी भवत्याः कृते प्रश्नः इदानीं प्रतीक्षा कृते नास्ति कानि अक्षराणि अलङ्काराणि भवद्भिः उत्तरं ददातु कानि अक्षराणि अलङ्काराणि भवति भवद्भिः चत्वारि अक्षराणि अलङ्काराणि भवति ददातु प्रतीक्षा उत्तरं ददातु कानि अक्षराणि अलङ्काराणि भवद्भिः अनन्तरं मङ्कड महोदयस्य कृते प्रश्नः भविष्यति चत्वारि अक्षराणि अलङ्काराणि भवद्भिः किमपि उत्तरं न ददाति भवती तथैव उक्तवती यथा सा भगिनी उक्तवती देवाङ्ग महोदय कुत्र अस्ति आगच्छतु कुत्र अस्ति कृपया पुनश्च पुनः प्रश्नं करोमि कुत्र अस्ति देवाङ्ग महोदय कानि अक्षराणि अलङ्काराणि भवद्भिः जवाहरलाल नेहरू अक्षराणि अलङ्काराति भवनि न मंजुनाथ महोदय कानि अक्षराणि अलङ्काराणि भवद्भिः अहं वदामि तिष्ठतु अहं वदामि चत्वारि अक्षराणि भवद्भिः म्यूट् करोतु सुनीता भगिनी वदतु पञ्च अक्षराणि अर्ध अक्षराणि अस्तु समापयतु इदानीं तिष्ठतु न उत्तरं तद् नास्ति यद् भवती ददति अस्तु देवाङ्ग मङ्कड महोदय अयमेव प्रश्नः करोतु मां करोतु भवान् पृच्छतु कानि अक्षराणि अलङ्काराणि भवद्भिः इति प्रश्नं करोतु कानि अक्षराणि अलङ्काराणि भवति भवद्भिः कानि अक्षराणि अलङ्काराणि भवतिः चारुशिला भगिनी प्रश्नं करोतु भवद्भिः इति पदं योजयतु कानि अक्षराणि अलङ्काराणि भवतिः भवद्भिः प्रमोदः उत्तरमस्ति प्रमोदः अवगतम् मम प्रश्नः अस्ति प्रौढसंस्कृतं कानि अक्षराणि अलङ्काराणि भवद्भिः तिष्ठतु 1:5 तुलसीराम मिट् करोतु परन्तु सरलतया कः प्रश्नः आसीत् भवत्याः नाम किं भवतः नाम किं सरल संस्कृतं सरल मानकयुक्त संस्कृतं शास्त्रोक्तमस्ति अयमेव प्रश्नः प्रौढत्वेन कानि अक्षराणि अलङ्काराणि भवद्भिः उत्तरं तु सः एव अस्ति तथा संस्कृत पठन समये सरल संस्कृततः प्रौढ संस्कृतं प्रति अस्माभिः गन्तव्यं प्रतिदिनम् एकपद पुरस्सर अस्माभिः करणीयम् अवगतं खलु तथा एकः इदानीं वयं बालकद्वयम् इति वदामः मन्दे अग्रे किञ्चित् व्याकरणं पठित्वा तदपि अस्माभिः साधनीयम् अस्ति तत्सर्वं साधनीयम् अस्माभिः लीलावती ग्रन्थः पठनीयः खलु चारुशिला भगिनी न लिखतु लेखने किमपि न भवति अस्माभिः लीलावती ग्रन्थः पठनीयः खलु तदर्थं तु अस्माकम् इतोपि यावत् अस्माकं सम्भाषण
शीलता सम्भाषणम् अधिकं सम्यक् भविष्यति, व्याकरणं किञ्चित् पठनीयं भविष्यति। इदानीं तु अस्माकं प्रवेशः एव अस्ति। वयं पूर्वं चिन्तयामः संस्कृतम् अत्यन्तं कठिनं, परन्तु इदानीं किं चिन्तयामः? संस्कृतम् अत्यन्तं सरलम् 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 बहु प्रवेश अस्ति। अनम्यूट करोतु, अनम्यूट कृत्वा वदन्तु कृपया। आम् तर्हि अन्ये सर्वे म्यूट कुर्वन्तु। हरि ओम् भगिनी अस्ति खलु? आम् आम् महोदय। द्विचक्रिका का अस्ति? द्विचक्रिका, द्विचक्रयानं, द्विचक्रयानं, कारयानं, कारयानं, अयोगामि, अयोगामि, विमानं, विमानं, भारवाहकं, भारवाहकं, नौका, लोकयानं, लोकयानं, त्रिचक्रिका, त्रिचक्रिका, अश्वशकटं, अश्वशकटं, इदानीं पश्यन्तु। बालः अस्ति, शुनकः अस्ति, बालिका अस्ति। बालः ताडयति, बालः ताडयति, दण्डः अस्ति। बालः केन ताडयति? बालः दण्डेन ताडयति। बालः केन ताडयति? बालः दण्डेन ताडयति। बालः पिबति, बालः पिबति। चषकः अस्ति। बालः केन पिबति? बालः चषकेन पिबति। बालः चषकेन पिबति। सा भोजनं करोति। सा हस्तेन भोजनं करोति। सा केन भोजनं करोति? सा हस्तेन भोजनं करोति। बालिका क्रीडति। बालिका कन्दुकेन क्रीडति। बालिका कन्दुकेन क्रीडति। शिक्षकः, शिक्षकः अस्ति, छात्रः अस्ति। शिक्षकः दण्डेन ताडयति, दण्डेन ताडयति। शिशुः, शिशुः अस्ति। शिशुः चमसेन खादति। शिशुः चमसेन खादति। शिक्षकः अस्ति। शिक्षकः लिखति। शिक्षकः केन लिखति? शिक्षकः सुधाखण्डेन लिखति। शिक्षकः सुधाखण्डेन लिखति। बालकः अस्ति, जलं पिबति।
बालकः चषकेन जलं पिबति बालकः चषकेन जलं पिबति महोदय प्रवेश महोदय दण्डः दण्डेन दण्डः दण्डेन चषकः चषकेन चमसः चमसेन दन्तकुर्चः दन्तकुर्चेन यथा अत्र लिखितमस्ति हस्तः हस्तेन दन्तकुर्चः दन्तकुर्चेन दन्तकुर्चः दन्तकुर्चेन सुधाखण्डः सुधाखण्डेन कन्दुकः कन्दुकेन कंसः कंसेन स्पष्टमस्ति यथा बालकः दण्डेन ताडयति राधा हस्तः हस्तेन लिखति अहं चषकेन जलं पिबामि अहं चषकेन जलं पिबामि रोहितः हस्तः हस्तेन ददाति रोहितः हस्तेन ददाति स्पष्टमस्ति आम् एकमेकं वाक्यं वदन्ति इदानीं नामानि लिखन्तु भवन्तः भवत्यः नवीन महोदय वदतु बालकः हस्तेन ददाति सम्यक् सुशीलेन्द्र महोदय बालकः फेनकेन दन्तधावनं करोति दन्तकुर्चः दन्तकुर्चेन दन्तधावनं करोति फेनकेन स्नानं करोति वाहनं वाहनेन गच्छति कन्दुकः कन्दुकेन क्रीडति उपनेत्रम् उपनेत्रेण पश्यति आम् आनंद महोदय वदतु उपनेत्रेण पश्यति पुनः पुनः वदतु वाक्यम् उपनेत्रेण पश्यति न अहम् उपनेत्रेण पश्यामि यदा अहमस्मि चेत् पश्यामि सः पश्यति अहं पश्यामि पुनः वदतु महोदय एक वाक्यम् अहम् उपनेत्रेण पश्यामि सम्यक् सम्यक् रत्ना भगिनी वदतु अहं चक्रिकेन विद्यालयं गच्छामि इदानीं केवलं पुल्लिङ्गं पुल्लिङ्गं हस्तः हस्तेन दन्तकुर्चः दन्तकुर्चेन मम माता दण्डेन ताडयति सम्यक् मम माता दण्डेन ताडयति समीचीनम् आम् कन्दुकेन क्रीणामि राधिका भगिनी चमसेन रसगोलकं खादामि सम्यक् मनीष महोदय अहं फेनकेन स्नानं करोमि सम्यक् राजेश्वरी भगिनी कन्दुकः कन्दुकेन क्रीडति राजीव महोदय अहं वदामि आदर्शः कन्दुकेन क्रीडति आदर्शः कन्दुकेन क्रीडति सम्यक् आयुष महोदय अहं वाहनेन गच्छामि सम्यक् ज्योत्स्ना भगिनी अहं वदामि आं महोदय अहम् उपनेत्रेण पश्यामि मानस महोदय अहं वदामि बालकः कन्दुकेन क्रीडति सम्यक् बालकः कन्दुकेन क्रीडति आं वदतु महोदय अहं दन्तकूर्चेन दन्तधावनं करोमि सम्यक् अहं दन्तकुर्चेन दन्तधावनं करोमि सुनील कुमार महोदय धन्यवादः अहं चषकेन फलरसं पिबामि अहं चषकेन फलरसं पिबामि सम्यक् प्रणवी भगिनी अहं वदामि विजयश्री
आं वदतु भगिनि। शिक्षिका साधक चौपीस साधकान् सुधाखण्डेन लिखति। सम्यक्, शिक्षिका सुधाखण्डेन लिखति, समीचीनम्। महोदय अहं कृष्ण वदामि। वदतु भगिनि। अहं वदामि महोदय। आं वदतु। उषा वाहनेन सुनीता। देवालयं गच्छति। महोदय शङ्कर महोदय वदतु। कृष्ण वदतु। शङ्कर महोदय। वयम् अन्तर्जालेन संस्कृतं पठामः। वयम् अन्तर्जालेन संस्कृतं पठामः। आं सम्यक्। अहं कार्यालय वाहनेन गच्छामि। सम्यक्। सुजित महोदय वदतु। कृष्ण वदामि। आम् आं वदतु। बालकः जनकस्य कृते उपहारं ददाति। न अत्र जनकस्य कृते नास्ति इदानीम्। इदानीं साधनम् अस्ति। साधनं यथा वाहनं, वाहनेन दण्डः साधनं भवति। बालः दण्डेन ताडयति। दण्डं साधनमस्ति। कन्दुकेन क्रीडामि। सम्यक्, अहं कन्दुकेन क्रीडामि। गौरव महोदय उक्तवान्। भारती भगिनी वदतु। वृद्धः दण्डेन मध्यम गच्छति। वृद्धा दण्डेन मन्दं मन्दं चलति। अहं लोकयानेन इंदोर क्षेत्रं गच्छामि। सम्यक्, अहं लोकयानेन इंदोर क्षेत्रं गच्छामि। सम्यक्। धन्यवादः महोदय। आम् आम्। गणेश महोदय वदतु। गणेश महोदय अस्ति। सुनीता भगिनी वदतु। शिक्षकः सुधाखण्डेन लिखति। प्रतीक्षा भगिनी। शिक्षकः अहं कर्णेन शृणोमि। सम्यक्, अहं कर्णेन शृणोमि। हरि महोदय, हरि जैन महोदय। हरि महोदय। अहं द्विचक्रेण गच्छामि। न महोदय, इदानीं पुल्लिङ्ग शब्दः, पुल्लिङ्गः शब्दः। बालकः, गायकः तथा भवति। दण्डः, चषकः, चमसः, दन्तकुर्चः, दन्तपीनः। आम्। बालकः चषकेन जलं पिबति। बालकः चषकेन जलं पिबति। बालकाः तत्र भवति चषकेन जलं पिबन्ति। प्रायः समयः तो जातः। अद्यतन अभ्यासलिङ्ग स्थापितवान् वा महोदय? ध्वनिः श्रूयते मम? आं महोदय। आम् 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 महोदय। प्रश्नः अस्ति महोदय। सुनीता प्रश्न महोदय, मम गृहकार्यं कदापि लिङ्के न आगच्छति। मूर्ति महोदय, का समस्या अस्ति भगिन्याः? अत्रैव स्थापितम् भगिनी, अत्रैव स्थापितम् अस्मि। न आगच्छति। आनयति। पश्यतु कृपया। इदानीमेव अत्रैव अस्ति। महोदय, मम लिंक अनसब्सक्राइब हो गए। अच्छा, तर्हि एकवारं लिंक मेल द्वारा एव प्रेषयतु महोदय। महोदय, मेल द्वारा प्रेषयितुं न शक्नुमः। किञ्चित् एवं वा? अस्तु अस्तु अस्तु। अनम्यूट् करोतु महोदय, अनम्यूट् करोतु। एकवारं मूर्ति महोदय अनम्यूट् करोतु।
Okay. नमो महोदय, क्षम्यतां. my Google link got unsubscribed. I have added you back, Jyotsna ji. I have added you back today morning itself when you sent me the email. महोदय, एकः सन्देहः. अनिता भगिनी. ह्यः लिङ्क् दत्तम् आसीत् किल, तत्र वयम् उत्तरं प्रेषितवन्तः. तत् सम्यक् आसीत् वा न वा इति, समीचीनम् आसीत् वा न वा इति न जानीमः. उत्तराणि यदि भवन्तः न तत् प्राप्तं वा समीचीनतया? अहं किं कुर्मः, ये जनाः सम्यक् उत्तराणि प्रेषयन्ति तानि सूची अहं ईमेल् मध्ये प्रेषयामि, स्थापयामि, गूगल मीट् मध्ये स्थापयामि. तत्र पश्यतु कृपया. प्राप्तं वा तदेव प्राप्तं वा न वा इति सन्देहः. अस्तु. ये जनाः सम्यक् प्रेषयन्ति तासु नामासु अहं गूगल ग्रुप् मध्ये ये जनाः सम्यक् उत्तराणि लिखित्वा स्थापयन्ति, नाम येषाम् उत्तराणि तत्र भवन्ति, तदा महोदय तेषां नामानि स्थापयिष्यन्ति. समापयामः. महोदय, मूर्ति महोदय, my Google link got unsubscribed yesterday night. I have already added you back today morning, Jyotsna. I have already. No, I didn't get. Since morning, I haven't got any mail. It takes some time sometimes, but I have added you back. Please check again. Wait for some time. अस्तु. महोदय, yesterday's homework actually I have uploaded, but it didn't get uploaded. Yes. Yesterday. इदानीम् अहं किञ्चित् आङ्ग्ले वदामि सर्वार्थ कृते. Yesterday's homework was a test basically for you all to essentially try to upload this thing. It has worked for about 145 people. So if there is an issue, I think it is probably on your end and not really on our end. Few things that I have seen people have issues with are that when they record in a cell phone, it comes as in a M4A format, and I have already put a link there. There are many online converters. You can use that M4A to convert to MP3. And please practice this process, because it is important that you practice this and upload it properly, because this is one of the questions. This is how. Murthy Mohoday, Murthy Mohoday, both Sir, I have question. Tishtatu Bhagini, Tishtatu. No more questions, please. Murthy Mohoday, Bhavan Swasya Anupatra Sanketam Atra Sthapayetu. Kripaya Asya Kakshayah Kinchita Tad Bhavatu. यदि भवन्तः अन्तिम समय लिखन्ति, यदि आदौ एव यदि एतत् सर्वम् अत्र चैट बॉक्स मध्ये लिखति चेत् महोदय सर्वं पश्यति. कृपया तस्मै भवन्तः ईमेल द्वारा एव प्रेषयन्तु. अस्तु, समापयामः. इदानीं गायत्री भगिनी कल्याण मन्त्रं स्वीकरोतु. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, कश्चित् दुःखभाग् भवेत्. शान्ति शान्ति शान्तिः. सर्वेभ्यः धन्यवादः. धन्यवादः महोदय. धन्यवादः. संस्कृतं जयतु भारतं. जय श्री राम. जय श्री राम. जय श्री राम.